श्रीगुरुभ्यो नमः हरे ॐ वक्रतुण्डमहाकाय शूर्यकोटे समप्रभ निविघ्नं कुरु मे देवः सर्वकार्येषु सर्वदा भुवनेश्वराः देवार्दिष्ठं पुनं चित्ति वन्दे सारजनार्दनं वन्देऽहं मङ्गलात्मानं भासन याज्ञवैं मुने श्रेष्ठ कृष्ण हरिहर प्रभो जिते जितक्रोधम सदा ध्यानं परायणं आनंदं निलयं वंदे जोगानंद मुनेर वेद शिव शिव वेदो वेद एव सदा पठेत ओम हरि ओम ॐ श्री परमात्मने नमः अतो पञ्चदशोऽध्यायः श्रीपुरुषोत्तमयोगास्त्री भगवानुवाच उद्मूलमधस्साखामस्वतं प्राहुरभ्ययं छन्दां यस्य परणानि जस्तं वेद सवेदवेत् अधश्च वृद्धं प्रसृता तस्य शाखा गुणाप्रवृद्धा विषयप्रवालाः अधश्च मूलाननुसन्ततानि कर्मानुबन्धेन मनोस्य लोके नरोपमस्मे हततोपलभ्यते नन्तो न चादीनसम्प्रतिष्ठा अशुभत्तमेन सुमूलाङ्मसङ्गशस्त्रेण दृढेन छित् वा तथा पदं तत्परिमागिताभ्यं गतानानि वर्तन्ते भूयाः तमेव चाद्यङ्पुरुषङ्प्रबध्ये यथा प्रवृत्ते प्रसृता पुराणे निर्माणमोहाजितसङ्गदोषा अत्यात्मरीत्या विनिब्रूतकामाः दम्भेर्विमुक्ता सुगदोखसङ्गै गच्छन्ते मोढापदमङ्गयं तत् तद्भाषयते सौर्यो नु सङ्कोणपापकः यद्गत्वाणिनिवर्तन्ते तद्भामङ्ग् परमं मम ममैवांशो जीवलोके जीवभूता सनातनः मनषष्ठानिन्द्रियाणि प्रकृतिष्ठानि कर्षदे सरे रंजतमाप्नोति दस्वापच्वात्मते स्मरः गृभे द्वैतानि सञ्जातिर्वायुगन्धानि वासयात् स्तोत्रं चक्षुः च रसनं घ्राणमेव च अधेष्टाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि भुञ्जानम् वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः दन्तो जोगिनश्चै न पश्यन्तात्मानवस्थितं जग्नो पश्यन्ति चेतसः यदा द्वित्वं गतं तेजो जगदभाषयतेऽखलं यच्छन्द्रामचि यच्चाग्नौ तत्तेजविद्यमामगं गामाविष्पजभूतानि धारयाम्यहमोजसा उष्णामी चौषधि सर्वममुत्पार्शात्मकः अहं वैश्वानरोमुत्मा प्राणिनं देवमाश्रितः प्राणपाणसमायुक्तापचमञ्जं चतुर्विधम् सर्वास्वचाहिष्ट माता स्मृति ज्ञान पपोहन च वेदैश्च सर्वैरहमे विद्यो वेदांत कृत वेद विदेद चाहम वावैवं पुरुषो लोके खरश्चाक्षर एव च उच्यते उत्तमः पुरुषस्तन्या परमात्मे तुधरा

ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णाञ्जनसंवादे पुरुषोत्तमयोगनामपञ्चदशोऽध्यायः श्रीकृष्णार्पणमस्तुः कृष्णाय वासुदेवाय देवके नन्दनाय च नन्दगोपगुमाराय गोविन्दाय नमो नमः हरे हे ॐ